अथ ब्रह्मवर्गः। सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोन्भवायः सन्तानो वर्णास्युर्ब्राह्मणादयः। सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ वंशोन्भवायः सन्तानो वर्णास्युर्ब्राह्मणादयः। विप्रक्षत्रियविच्छूद्राश्चातुर्वर्ण्यमिति स्मृतं राजबीजी राजवंश्यो बीज्यस्तु कुलसम्भवः। विप्रक्षत्रियविच्छूद्राश्चातुर्वर्ण्यमिति स्मृतं राजबीजी राजवंश्यो बीज्यस्तु कुलसम्भवः। महाकुलकुलीनार्य सभ्यसज्जनसाधवः ब्रह्मचारी गृहीवानप्रस्थो भिक्षुश्चातुष्टये। महाकुलकुलीनार्य सभ्यसज्जनसाधवः ब्रह्मचारी गृहीवानप्रस्थो भिक्षुश्चतुष्टये। आश्रमो स्त्रीद्विजात्यग्रजन्मभूदेववाडवाः विप्रश्च ब्राह्मणोऽसौ षट्कर्मायागादिभिर्वृतः। आश्रमो स्त्रीद्विजात्यग्रजन्मभूदेववाडवाः विप्रश्च ब्राह्मणोऽसौ षट्कर्मायागादिभिर्वृतः। विद्वान् विप्रश्चिद्दोषज्ञः संसुधीः कोविदो बुधः धीरो मनीषीज्ञः प्राज्ञः संख्यावान् पण्डितः कविः। विद्वान् विप्रश्चिद्दोषज्ञः संसुधीः कोविदो बुधः धीरो मनीषीज्ञः प्राज्ञः संख्यावान् पण्डितः कविः। धीमान् सूरिः कृतिकृष्टिर्लब्धवर्णो विचक्षणः दूरदर्शी दीर्घदर्शी श्रोत्रियच्छान्दसौ समौ। धीमान् सूरिः कृतिकृष्टिर्लब्धवर्णो विचक्षणः दूरदर्शी दीर्घदर्शी श्रोत्रियच्छान्दसौ समौ। मीमांसको जैमिनीये वेदान्ती ब्रह्मवादिनी वैशेषिके स्यादौ लूक्यः सौगतः शून्यवादिनिः। मीमांसको जैमिनीये वेदान्ती ब्रह्मवादिनी वैशेषिके स्यादौ लूक्यः सौगतः शून्यवादिनिः। नैयायिकस्त्वक्षपादः स्याद्वादिक आर्हकः चार्वाकलौकायतिकौ सत्कार्ये साङ्ख्यकापिलौ। नैयायिकस्त्वक्षपादः स्याद्वादिक आर्हकः चार्वाकलौकायतिकौ सत्कार्ये साङ्ख्यकापिलौ। उपाध्यायोऽध्यापकोऽथ स्यान्निषेकादिकृद्गुरुः मन्त्रव्याख्याकृदाचार्य आदेष्टा त्वध्वरे व्रती। उपाध्यायोऽध्यापकोऽथ स्यान्निषेकादिकृद्गुरुः मन्त्रव्याख्याकृदाचार्य आदेष्टा त्वध्वरे व्रती। यष्टा च यजमानश्च स सोमवति दीक्षितः इज्याशीलो यायजूको यज्वातु विधिनेष्टवान्। यष्टा च यजमानश्च
स सोमवति दीक्षितः इज्याशीलो यायजूको यज्वातु विधिनेष्टवान् स गीष्पतिष्ट्यास्थपतिः सोमपीथी तु सोमपाः सर्ववेदाः स येनेष्टो यागः सर्वस्वदक्षिणः स गीष्पतिष्ट्यास्थपतिः सोमपीथी तु सोमपाः सर्ववेदाः स येनेष्टो यागः सर्वस्वदक्षिणः अनूचानः प्रवचने साङ्गेऽधीति गुरोस्तु यः लब्धानुज्ञः समावृत्तः सुत्वात्वभिषवे कृते अनूचानः प्रवचने सोङ्गेऽधीति गुरोस्तु यः लब्धानुज्ञः समावृत्तः सुत्वात्वभिषवे कृते छात्रान्ते वासिनौ शिष्ये शैक्षाः प्रथमकल्पिकाः एकब्रह्मव्रताचारा मिथः सब्रह्मचारिणः छात्रान्ते वासिनौ शिष्ये शैक्षाः प्रथमकल्पिकाः एकब्रह्मव्रताचारा मिथः सब्रह्मचारिणः सतीर्थ्यास्त्वेकगुरवश्चितवानग्निमग्निचित् पारम्पर्योपदेशे स्याद् ऐतिह्यमितिहाव्ययम् सतीर्थ्यास्त्वेकगुरवश्चितवानग्निमग्निचित् पारम्पर्योपदेशे स्याद् ऐतिह्यमितिहाव्ययम् उपज्ञाज्ञानमाद्यं स्यात् ज्ञात्वारम्भ उपक्रमः यज्ञः सवोध्वरो यागः सप्ततन्तुर्मखः क्रतुः उपज्ञाज्ञानमाद्यं स्यात् ज्ञात्वारम्भ उपक्रमः यज्ञः सवोध्वरो यागः सप्ततन्तुर्मखः क्रतुः पाठो होमश्च चातिथीनां सपर्यातर्पणं बलिः एते पञ्चमहायज्ञा ब्रह्मयज्ञादिनामकाः पाठो होमश्चातिथीनां सपर्यातर्पणं बलिः एते पञ्चमहायज्ञा ब्रह्मयज्ञादिनामकाः समज्या परिषद्गोष्ठी सभा समिति संसदः आस्थानी क्लीवमास्थानं स्त्रीनपुंसकयोः सदः समज्या परिषद्गोष्ठी सभा समिति संसदः आस्थानी क्लीवमास्थानं स्त्रीनपुंसकयोः सदः प्राग्वंशः प्राग्घविर्गेहात् सदस्या विधिदर्शिनः सभासदः सभास्ताराः सभ्याः सामाजिकाश्च ते प्राग्वंशः प्राग्घविर्गेहात् सदस्या विधिदर्शिनः सभासदः सभास्ताराः सभ्याः सामाजिकाश्च ते अध्वर्यूद्गातृहोतारो यजुः सामर्ग्विदः क्रमात् आग्निध्राद्या धनैर्वार्या ऋत्विजो याजकाश्च ते अध्वर्यूद्गातृहोतारो यजुः सामर्ग्विदः क्रमात् आग्निध्राद्या धनैर्वार्या ऋत्विजो याजकाश्च ते
वेदिः परिष्कृता भूमिः समे स्थण्डिलचत्वरे चषालो यूपकटकः कुम्भासुगहनावृतिः वेदिः परिष्कृता भूमिः समे स्थण्डिलचत्वरे चषालो यूपकटकः कुम्भासुगहनावृतिः यूपाग्रं तर्म निर्मन्थ्य दारुणित्वरणिर्द्वयोः दक्षिणाग्निर्गार्हपत्या हवनीयौ त्रयोऽग्नयः यूपाग्रं तर्म निर्मन्थ्य दारुणित्वरणिर्द्वयोः दक्षिणाग्निर्गार्हपत्या हवनीयौ त्रयोऽग्नयः अग्नित्रयमिदं त्रेता प्रणीतः संस्कृतो नलः समूह्यः परिचाय्योपचाय्यावग्नौ प्रयोगिणः अग्नित्रयमिदं त्रेता प्रणीतः संस्कृतो नलः समूह्यः परिचाय्योपचाय्यावग्नौ प्रयोगिणः